ஆர்யா தசகம் எபிசோட் ரெண்டு ஐம்பத்தி ஒன்று ஸ்லோகத்திலேருந்து எழுபத்தி அஞ்சு முடியா அகிலாகமயந்திர தந்த மந்திரமயி அதிசீதம் மானசம் விஷமசரத்ரோகி ஜீவனோபாயைகி നന്ദതി മമ ഹൃദി കാസന മന്ദിരയന്ദി നിരന്തരം കാഞ്ചീം ഇന്ദുരവിമലകുസ ബിന്ദുവിയന്നാദപരിണദരുണീ സംബാദദാസ്വർണംവാദയുന്നുരസിിം മനസിജന കംബാദരോഗി ചിത്തവൈഷ്യം अनुमिदकुशकाडिन्याम् अधिवक्षस्पीडभङ्गजन्मभुर्मिभोगो आनन्ददाम्बजेदाम् आनङ्गनङ्गब्रह्मतत्त्वबोधिशिराम् ऐ सिशिशि पासाङ्गुसधरहस्तान्दं विस्मयार्घवृत्तान्दं अधिकाञ्चीनिगमवसाम् चित्तान्दं शूलभाणि सुन्दम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकांक्षिमधुलाम् आद्यां विस्फूर्तिमात्र्ये विद्यां मोगोवि जटिलदुर्गधि सोऽगोविस्मरदि यक्षणं भवति एको भवति भवति स लोगोत्र कीर्तिरेव कामाक्षी पञ्जदसवर्णरूपं कञ्जनकाञ्चिविकारदौरेयं पञ्जसरीयं सम्भोगो वञ्जनवैदख्यमूलवलम्बे परिणदवधिं सदुर्दा पदवीं सुधियां समेत्य सौ सौषुम्नीं पदशिल्पं दां नमामि कामाक्षीम् आदिशन् मम गुरुराट् आदिक्षान्दशरात्मिकां वेद्यां स्वादिष्टशापदण्डां निर्दिष्टामेव कामपीडकदां दुश्यामि हर्षिदस्मरसासनया काञ्चीपुरीकृदशनया ಸ್ವಾನೆಯ ಸಕಲ ಜಗತ್ ಪಾಸನೆಯ ಕಲಿದಂಬಸನೆಯ ಪ್ರೇಮವಧೀ ಗಂಭಾ ಸೇಮವದಿ ಯದಿ ಮನಸ್ಸು ಭೂಮವದಿ ಸಾಮವಧೀ ನಿತ್ಯಕಿರ ಸೋಮವಧಿ ಶಿರಸಿ ಪದಿ ಹೈಮವಧೀ ಕೌದುಕಿ ನಗಂ ಕೌಸುಮಸ ಕೀಳಿ ದೇನಾ कुलदैव देन मकन्धा कुट्मलमुत्रां दुनोदु न प्रतिभा यो नाके वि मिलद देहा स्वागा सगाय तिलकेन सकारमूलदेशे संवितृभाकुटुम्बिनीरमदे कुसुमसरगर्वसंवत् पादि काञ्चिदेशकदम् ताभिधमस्मिन् कदमभि गोविधमन्दर्मया मनोरत्नं तत्तशत्वारण्यं तरदलितकुसुम्बसम्प्रदारुण्यं कलयेनवतारुण्यं कम्बादडसीम्नि किमभि कारुण्यम् अधिकाञ्जि वर्तमानाम् अदुलां करवाणि पारणामक्ष्णोः आनन्दभागभेदाम् अरुणिमपरिणामगर्वपल्लविदां बाणशुनिपासकार्मुगपाणिमं कमविकामपीडकदं येन दर कोणशोनं शोणिमपरिभागभेदमाकलये किं वा फलदि ममान्यैः ಸಂವಾಧಗರಿ ದಮಸಂಬಾತಿ ಮನಸಿ ಕಾಕ್ಷಿ ಮಂಜೇ ಸದಾಶಿವಮೇ ಪರಸಿ ವಯಮಯಲಲಿತಬೌಷ್ಪರ್ಯಂಗೇ ಅಧಿಶಕ್ರಮಧ್ಯಮಸ್ತೆ ಕಾಕ್ಷಿ ನಮ ಕಮಿ ಮಮ ಭಾಗ್ಯ ಲಕ್ಷ್ಯಸ್ ಕಾಮಬೀಡೀಸಿಗಯ ಕನಕೃಂಬಾಂಬೂರಾಗ ಶುದಿಯುವದಿ ಕುಂದಲಿ ಕುಂದಲೀಮಣಿ ದುಗಿನ ಶೈಲಪಾಲಿಗಯಾಮಿ ಪುರಹರಜಾ ಮಾಯೇ ತವ ತರುಣಪಲ್ಲವಾಯೇ ಶರಣೆ ಚಂತ್ರಾಭರಣೆ ಕಾಂಜೀಶರಣೇ ನನಾರ್ತಿ ಸಂಹರಣೇ ಮೂರ್ತಿಮದಿ ಮುಕ್ತಿಬೀಜೇ ಮೂರ್ತಿ ಸ್ಥಬಗಿದ ಸಘೋರ ಸಾಮ್ರಾಜ್ಯ ಮೋದಿತ ಕಂಬಾಗೂಲೇ मुहुर्मुर्मसि मुमुदिशास्माकं वेदमयीं नादमयीं बिन्दुमयीं परभदोत्यदिन्दुमयीं मन्द्रमयीं तन्द्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमदन पुण्यकोडि मनसि मम कामकोडे विगरधु करुणाविभागपरिवाणी ಸರ್ವಮಂಗಳ ಮಾಂಗಲ್ಯ ಶಿವೇ ಸರ್ವಾರ್ಥಸಾದಿಗೆ ಶರಣ್ಯೇತ್ರಿ ಎಂಬ ಗೌರಿ ನಾರಾಯಣಿ ನಮೋಸ್ತು